जो भक्त शिव जी के समीप बिल्वाष्टक का पाठ करते हैं वे समस्त पापों से मुक्त हो जाते हैं और अंत में शिवलोक को प्राप्त होते हैं। अथ श्री बिल्वाष्टकम् त्रिदलम् त्रिगुणाकारम् त्रिनेत्रम् चात्रयायुधम् त्रिजन्म पाप संहारम् बिल्वपत्रम् शिवार्पणम् त्रिशाखैर बिल्वपत्रैश्च यच्छिद्रैः कोमलैः शुभैः शिवपूजां करिष्यामि बिल्वपत्रम् शिवार्पणम् अखण्ड बिल्वपत्रेण पूजिते नन्दिकेश्वरे शोध्यन्ति सर्व पापेभ्यो बिल्वपत्रम् शिवार्पणम् शालिग्राम शिलामेकाम् विप्राणाम् जातु अर्पयेत् सोमयज्ञ महापुण्यम् बिल्वपत्रम् शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेयशतानि च कोटिकन्या महादानम् बिल्वपत्रम् शिवार्पणम् लक्ष्म्याः स्तनत उत्पन्नम् महादेवस्य च प्रियम् बिल्ववृक्षम् प्रयाक्षामि बिल्वपत्रम् शिवार्पणम् दर्शनम् बिल्ववृक्षस्य स्पर्शनम् पापनाशनम् अघोर पाप संहारम् बिल्वपत्रम् शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय बिल्वपत्रम् शिवार्पणम् बिल्वाष्टकमिदं पुण्यम् यः पठे शिवसन्निधो सर्वपाप विनिर्मुक्तः शिवलोकं वाप्नुयात् इति बिल्वाष्टकं सम्पूर्णम्।